शक्तिमनहेन्दुराष्ट्राङ्गभूता प्रभो शक्तिमन हिन्दुराष्ट्राङ्गभूता इमे सादरन्त्वा नमामो वयम् इमे सादरन्त्वा नमामो वयम् त्वदीयाय कार्याय बद्धा कटीयम् त्वदीयाय कार्याय बद्धा कटीयम् शुभामासि सन्देहि तत्पूर्तये शुभामासि सन्देहि तत्पूर्तये अजय्याञ्च विश्वस्य देहि स शक्तिम् अजय्याञ्च विश्वस्य देहि स शक्तिम् सुशीलं जगद्देननं ब्रह्मवेत् सुशीलं जगद्देनं भवेत् सुतं च वयत्कण्टकाकीर्णमार्गम् पञ्चवयत्कण्टकाकीरमार्गम् स्वयं स्वीकृतन्नः सुगं कारयेत् स्वयं श्रीकृतः सुगं कारयेत् समुत्कर्षनिश्रेयसस्यैकमुग्रम् समुत्कर्षनिश्रेयसस्यैकमुग्रम् परं साधनं नाम वीरवृतम् परं साधनं नाम वीरव्रतम् तदन्तः स्फुरत्वाक्षया ध्येयनिष्ठा तदन्तः स्फुरत्